Welcome to EPG Pathshala. EPG पाठशालायाः कृते सर्वेभ्यः आदौ स्वागतं व्याहरामि। अहं SLP आञ्जनेय शर्मा। अद्य गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति परिभाषायाः द्वितीयभागम् अध्यापयामि। इतः प्राक्तने पाठे अर्थात गौणमुख्य परिभाषायाः प्रथम पाठे गौणार्थः कः, मुख्यार्थः कः, गौणमुख्य परिभाषायाः उदाहरणं किं, प्रत्युदाहरणं किं, गौणमुख्य परिभाषा प्रातिपदिककार्ये एव प्रवर्तते न पदकार्ये, किं नाम पदकार्यत्वं, किं नाम प्रातिपदिककार्यत्वं, निपातोद्देश्यक कार्यं प्रौह्यसंज्ञारूपं कार्यं पदकार्यं वा प्रातिपदिककार्यं वा इत्यादयः अंशाः पूर्वम् अध्यापिताः। अद्य अन्ये केचन अंशाः अध्याप्यन्ते। तत्र आदौ पाठ्यांशस्य मुख्याः अंशाः। प्रथमतः गौणार्थत्व मुख्यार्थत्व विषये किञ्चित् विशेषज्ञानाय तद्बोधक वृत्ति विषयेपि किञ्चित् ज्ञास्यामः। अत्र परिभाषायां गौणपदेन गौणलाक्षणिक मात्रस्य ग्रहणं तस्य प्रयोजनञ्च गौणमुख्य परिभाषायाः पदकार्य विषयत्वेपि अग्निसोमौ माणवकौ इत्यस्य साधनम्, अग्निसोमौ माणवकौ इत्यस्य साधनं, शंकापूर्वकम् अस्याः पदकार्य मात्र विषयत्व साधनम्, अभिव्यक्तपदार्थाये इति श्लोकोऽपि एतत् परिभाषा अर्थ अनुवादक एव गौणमुख्यन्यायस्य प्रातिपदिक कार्य विषयकत्वं मुनित्रयसम्मतम् इत्यादयः अंशाः अत्र सन्ति। उपोद्घातः। तत्र गौणमुख्य परिभाषा विषये एतावत्पर्यन्तं केचन विषयाः अस्माभिः सोदाहरणं सप्रमाणं च ज्ञाताः। गौणमुख्य परिभाषायां गौणपदार्थः कः, मुख्यपदार्थः कः इति, परिभाषायाः उदाहरणं किं, प्रत्युदाहरणं किम् इति, गौणमुख्य परिभाषा पदकार्ये एव प्रवर्तते न तु प्रातिपदिककार्ये इति, प्रातिपदिककार्यं किं, पदकार्यं किं, निपातोद्देश्यककार्यं प्रातिपदिककार्यं वा पदकार्यं वा इत्यादयो विषयाः अस्माभिः ज्ञाताः। एतत् परिभाषा विषये एव अन्यानपि कांश्चन विषयान् अद्य पाठे ज्ञास्यामः। प्रथमतः गौणार्थत्व मुख्यार्थत्व विषये किञ्चित् विशेषज्ञानाय तद्बोधक वृत्ति विषयेपि किञ्चित् ज्ञास्यामः। सर्वेष्वपि शास्त्रेषु शब्दः द्विविधः, अर्थोऽपि द्विविधः, शब्दार्थयोः सम्बन्धरूपा वृत्तिश्च द्वेधा इति स्वीकृतमस्ति। इदं सामान्यतः अलङ्कारशास्त्रादिषु अन्यथाप्यस्ति। अन्योपि व्यापारः, अन्योपि शब्दः, अन्योप्यर्थः अस्ति। तत् इदानीम् अप्रस्तुतम्। प्रकृते यः शब्दः प्रसिद्धम् अर्थं बोधयति सः शब्दः वाचकशब्दः इति, अभिधायकशब्दः इति, शक्तशब्दः इति इत्यादि रूपेण व्यवह्रियते। तद्बोध्यः अर्थः वाच्यः इति, अभिधेयः इति, शक्यः इति इत्यादि पदैः व्यवह्रियते। एवं स एव शब्दः यदि मुख्यार्थ अन्वय अनुपपत्या समभिव्याहृत पदार्थेन सह अन्वयोपयोगिनं मुख्यार्थ अतिरिक्तम् अन्यम् अर्थं
यदि बोधयति सः एव शब्दः लक्षकः शब्दः इति लाक्षणिकशब्दः इति व्यवह्रियते। तेन बोध्यः अर्थः लक्ष्यार्थः अमुख्यार्थः इति च व्यवह्रियते। तत्र शब्दार्थयोः सम्बन्धरूपः व्यापारः अथवा वृत्तिः सापि द्वेधा इत्युक्तं खलु। तत्र शब्दः येन व्यापारेण प्रसिद्धमर्थं बोधयति सः अभिधाव्यापारः इति मुख्यव्यापारः इति एवं रूपेण व्यवह्रियते। यदि शब्दः येन व्यापारेण अप्रसिद्धं मुख्यार्थ संबंधिनम् अर्थं बोधयति सः व्यापारः लक्षणाव्यापारः इति अमुख्यव्यापारः इति व्यवह्रियते। इदानीं शब्दस्य अर्थस्य च मध्ये कश्चन संबंधः वर्तते इति अवश्यम् अंगीकृतं। यदा लक्षकशब्दः लक्ष्यम् अर्थं बोधयति लक्ष्यत्वेन अभिमता अर्थस्य वाच्यार्थस्य च कश्चन संबंधः अपेक्षितः। तथा सत्येव शब्दः अन्यमर्थं बोधयितुं प्रभवति। यदि संबंधं विना अपि शब्दः अर्थं बोधयेत् तदा यस्मात् कस्माच्चिदपि शब्दात् यः कोऽप्यर्थः प्रतीयेत तथा अनुभवः नास्ति। अतः न केवलं लक्षकस्थले वाचकस्थले लक्षकस्थले सर्वत्रापि शब्दार्थयोः सम्बन्धः अपेक्षितः। लक्षकशब्दस्य पूर्वं यः वाच्यार्थः अस्ति तस्य लक्ष्यत्वेन अभिमतार्थस्य च सम्बन्धः यदि सादृश्यरूपसम्बन्धः तदा सा वृत्तिः सम्बन्धात्मिका वृत्तिः गौणी वृत्तिः इति व्यवह्रियते। गौणी वृत्तिः इति व्यवह्रियते। तदा तु शब्दः गौणशब्दः तया वृत्त्या बोध्यः अर्थः गौणार्थः इति व्यवह्रियते। यथा वाचकशब्दस्थले सिंहो माणवकः अग्निर्माणवकः इत्यादौ सिंहशब्दः प्रसिद्धमर्थं बोधयतीति प्रसिद्धं मृगविशेषं बोधयतीति सः वाचकः। यदा तु अप्रसिद्धं सिंहसदृश माणवकार्थं बोधयति तदा तु लक्षकशब्दः। इदानीं सिंहशब्दः यदा स्वशक्यसम्बन्धिनम् अन्यं माणवकं बोधयति तदा स्वशक्यार्थस्य लक्ष्यस्य माणवकस्य च सम्बन्धः गुणसादृश्यरूपसम्बन्धः। अर्थात सिंहशब्दः स्वनिष्ठ शौर्य धैर्यादि गुणसदृश गुणवत्तारूप सादृश्येन स्वसदृशं माणवकं बोधयति। तदा सिंहशब्दः गौणः इत्युच्यते। यदि लक्षक एव शब्दः सः परन्तु गौणः इत्युच्यते गुणसादृश्यमूलकत्वात्। यदि तयोः शब्दार्थयोः सम्बन्धः सादृश्यातिरिक्तः सम्बन्धः भवति तदा सा शुद्धलक्षणा इत्युच्यते। सिंहो गौणस्थले तु गौणीलक्षणा इत्युच्यते। यदि सादृश्य अतिरिक्तः सम्बन्धः तदा सा लक्षणा शुद्धा लक्षणा इत्युच्यते। तेन बोध्योऽर्थः केवलं लक्ष्यार्थः इत्युच्यते। सामान्यतः गौणः इति नोच्यते, सः लक्ष्यार्थः इत्युच्यते। तथा च इदानीं किं पर्यवसितम् इत्युक्ते अमुख्यया वृत्त्या बोध्यार्थोऽपि कदाचित् शुद्धलक्षणया बोध्यते, शुद्धसम्बन्धं
आधारीकृत्य लक्षणया बोध्यते इति लक्ष्यः इति गुणसादृश्यमूलकतया यदि लक्षण अन्यार्थं बोधयति तदा अर्थः गौणः इति उच्यते इति सिद्धं। तथा च शब्दः वाचकः लक्षकः गौणः इति अर्थः वाच्यः लक्ष्यः गौणः इति च यद्यपि त्रेधा दृश्यते तथापि गौणः शब्दः लक्षकशब्दे एव अंतर्भूतः, गौणार्थः लक्ष्ये एव अंतर्भूतः इति वैयाकरणानां स्थितिः। नेक्स्ट, प्रकृते गौणमुख्ययोर्मुख्ये कार्यसंप्रत्ययः इति परिभाषया किं बोध्यते? व्याकरणशास्त्रविहितं कार्यं गौणे न प्रवर्तते किन्तु मुख्ये एव प्रवर्तते इत्युक्तं। तत्र गौणपदेन गौणलाक्षणिकस्यैव ग्रहणं न तु शुद्धलाक्षणिकस्य इति व्याख्यातृभिः उच्यते। तत्र फलम् अपि अस्ति। किमित्युक्ते सर्वत्र अग्निकलिभ्यां ढग् वक्तव्यः इति वार्तिकमस्ति। तत्र अग्निशब्देन अग्निशब्दात् ढक् प्रत्यये आग्नेयं हविः, अग्निः देवता अस्य आग्नेयं हविः इति भवति। तत्र अग्निशब्देन प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया अग्निशब्द प्रकृतिक लिंगबोधक प्रत्यय विशिष्टस्यापि ग्रहणं भवति, अथ च आग्नेयी शब्दस्य अपि ग्रहणं भवति इति बोध्यते। तथा च आग्नेयी शब्दे अग्निशब्दत्वम् अतिदिश्यते इत्यर्थः। तत्र अग्निशब्दः दाम्पत्यरूप संबंधेन अग्निसंबंधिन्यां स्त्रियां प्रवर्तते। तदा पुंयोगादाख्यायाम् इति सूत्रेण ङीष् भवति। अनन्तरं वृषाकप्यग्निकुशितकुशितानाम् उदात्तः सूत्रेण अग्निशब्दे इकारस्य ऐकारः आयादेशः इत्यादिकं भवति, आग्नेयी इति भवति। तथा च अग्निशब्देन आग्नेयी शब्दस्यापि ग्रहणं भवति। तत्र इदानीम् अग्निशब्दः गौणलाक्षणिको न किन्तु शुद्धलाक्षणिकः। कुतः? अग्निशब्दः दाम्पत्यरूप संबंधेन न तु सादृश्य संबंधेन स्वसंबंधिनीं स्त्रियं बोधयति इति कृत्वा स्त्रीबोधनवेलायाम् अग्निशब्दः शुद्धलाक्षणिक एव भवति, न तु गौणलाक्षणिकः। अतः अत्र एतादृश आग्नेयी शब्दात् अग्निशब्द स्वरूपात् शुद्धलाक्षणिकात् ढक् प्रत्ययवारणं न भवति गौणमुख्य परिभाषया। ततश्च तत्र आग्नेयी देवता अस्य इत्यर्थेपि आग्नेयी शब्दादपि सर्वत्राग्निकलिभ्यां ढक् वक्तव्यः इति वार्तिकेन ढक् प्रत्ययो भवति इति भैरवी व्याख्याता अत्र वदति। अतः गौणमुख्य परिभाषायां गौणपदेन गौणलाक्षणिकस्यैव ग्रहणं न तु शुद्धलाक्षणिकस्य इति एतद् अंशबोधनाय पूर्वं शब्दः द्विविधः, अर्थोऽपि द्विविधः, वृत्तिः द्विविधा इत्याद्यंशाः अत्र उपन्यस्ताः। गौणमुख्य परिभाषायाः पदकार्यविषयत्वेपि अग्निशोमौ माणवकौ इत्यस्य साधनम्। तत्र पूर्वपाठे अस्माभिः ज्ञातं गौणमुख्य परिभाषायाः पदकार्यविषयत्वेपि अग्निशोमौ माणवकौ इत्यस्य साधनम्। पूर्वपाठे अस्माभिः ज्ञातं गौणमुख्य परिभाषा पदकार्ये एव प्रवर्तते न तु प्रातिपदिककार्ये इति। पदकार्यं नाम किं? विशिष्य अर्थोपस्थापकं
विशिष्टरूपं यत्र सूत्रे निर्दिष्टं तत्सूत्रविहितं कार्यं पदकार्यं तादृशपदकार्ये एव गौणमुख्यपरिभाषा प्रवर्तते इति पूर्वमुक्तम्। यदि तत् तथैव स्वीक्रियेत तदा अग्निशोमौ माणवकौ इति रूपं न सिद्ध्यति इति शंका जायते। कथमिति चेत् ईदग्ने सोमवरुणयोः अग्नेस्तुत्स्तोमसोमाः इति सूत्रे च अग्नि सोम शब्दयोः विशिष्य साक्षात् उपादानमस्ति। तौ च शब्दौ विशिष्य अर्थोपस्थापकौ आनुपूर्वी विशेष विशिष्टौ च वर्तते। अतः तादृश विशिष्यार्थोपस्थापकं विशिष्टरूपं यत्र सूत्रे निर्दिष्टं तत्सूत्रविहितं कार्यं पदकार्यम् इत्युक्ते ईदग्ने सोमवर्णयोः सूत्रेण विहित ईत्वम् अग्नेः स्तुत् स्तोम सोमाः इति सूत्रविहितं षत्वञ्च पदकार्यमेव भवति। तत्र अग्नेः इति पदस्य सोम इति पदस्य च विशिष्य उपादानात्। तथा च अग्निश्च सोमश्च इति द्वन्द्वे अग्नि सोम इति स्थिते ईदग्ने सोमवर्णयोः सूत्रेण अग्निशब्दस्य ईकारादेशे अग्निसोम इति जाते अग्नेस्तुत् स्तोमसोमाः इति सूत्रेण सोमशब्दे सकारस्य षत्वे अग्निशोमौ माणवकौ इति प्रयोगः साधु भवति। तथा च ईदग्ने सोमवर्णयोः अग्नेस्तु स्तोमसोमाः इति सूत्रविहिते ईत्वषत्वे पदकार्ये ईदग्ने सोमवर्णयोः अग्नेः स्तुत् स्तोमसोमाः इति सूत्रविहिते ईत्वषत्वे पदकार्ये एव। अपि च अत्र अग्निशोम शब्दः गौणलाक्षणिकः इति च स्पष्टम्। यतोहि अग्निशोमौ माणवकौ इत्युक्ते अग्निशोम शब्दार्थस्य माणव शब्दार्थेन साकम् अभेदान्वयः न सम्भवति। अतः गुणसादृश्यात् लक्षणया अग्निशोम शब्दः अग्निशोम सदृश माणवकौ बोधयति। अतः अयं गौणलाक्षणिकः इत्यपि सिद्धमेव। अतश्च अस्य पदस्य गौणलाक्षणिकत्वात् अत्र पदकार्यत्व ईत्वषत्वयोः पदकार्यत्वाच्च कथम् अग्निशोमौ इति रूपसिद्धिः अग्निसोमौ इति खलु भवितव्यम् इति शंका। अत्र इदं समाधानं तत्र प्रथमतः अग्निः देवता सोमश्च देवता अग्निश्च सोमश्च इति देवतावाचकयोः अग्निसोमशब्दयोः द्वन्द्वसमासो भवति। इदानीम् अग्निसोमशब्दौ मुख्यार्थावेव। तत्र मुख्यार्थत्वात् द्वन्द्वसमासानन्तरम् अग्निशब्दस्य ईत्वं सोमशब्दस्य षत्वञ्च भवति। इदानीं गौणत्वं नास्ति इति कृत्वा गौणमुख्यपरिभाषा इदानीं न प्रवर्तते। अनन्तरम् अग्निशोमौ माणवकौ इति यदा जातं तदा माणवकशब्दसम्बन्धात् अग्निशोमशब्दः गौणलाक्षणिकः इति प्रतीतिर्भवति। तदानीम् अंतरंगत्वात् पूर्वमेव प्रवृत्तयोः ईत्वषत्वयोः पश्चात् जाता गौणत्व प्रतीतिः निवर्तिका भवितुं नार्हति। अतः अग्नि सोम शब्दयोः मुख्यार्थकयोः द्वन्द्वं कृत्वा ईत्वषत्वे च कृत्वा अनन्तरं माणवक शब्द संबंधेन अग्निशोमौ माणवकौ इति यदा प्रयुज्यते तदा गौणमुख्य परिभाषया ईत्वषत्ववारणं न भवति। अतः अग्निशोमौ माणवकौ इति प्रयोगः साध्वेव इति
न कोऽपि दोषः इति अत्र समाधानस्य आशयः। इदानीं शंका जायते, यदि अग्निशोमौ माणवकौ इति प्रयोगः साधुः इति निरूप्यते, तदा अग्निसोमौ माणवकौ इति प्रयोगः असाधुः स्यात् इति शंका जायते। तत्र भवतु अग्निशोमौ इत्येव साधु, अग्निसोमौ इति तु असाधु इति वदामः इति चेत् तथा वक्तुं न शक्यते। अग्नेः स्तुत स्तोम सोमाः इति सूत्रे भाष्ये वार्तिककार भाष्यकाराभ्याम् अयं शब्दः साधुत्वेन प्रयुक्तः वर्तते। तत्र सन्दर्भः एवं, अग्ने स्तुत स्तोम सोमाः इति एवं यदि न्यासः क्रियेत, अग्निसोमौ इत्यत्रापि षत्वं प्राप्नोति। अतः तत्र अग्नेर्दीर्घात् सोमस्य इति वचनं कर्तव्यम् इति वार्तिककारेण उक्तम्। अर्थात दीर्घान्तात् अग्निशब्दात् परस्य सोमशब्दस्य सकारस्य षकारादेशो भवति। तथा च अग्निशोमौ इत्यत्रैव षत्वं भवति। यत्र अग्निशब्दः दीर्घान्तो नास्ति अग्निसोमौ इत्यत्र, तत्र षत्वं न भवति इति तद्वार्तिककारस्य आशयः। परन्तु तत्र भाष्यकारेण उक्तं, तत्र हि वक्तव्यं न वक्तव्यं गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति तत्र समाधानम् उक्तम्। तथा च गौणमुख्यपरिभाषया अत्र ईत्व षत्वयोः वारणं भवति, प्रधानतया षत्वस्य वारणं भवति। अतः तदर्थम् अग्नेर्दीर्घात् सोमस्य इति वार्तिकं न कर्तव्यम् इति उक्तम्। अतश्च एतद् भाष्यात् किं ज्ञायते, अग्निसोमौ इति ईत्व षत्व रहितं रूपमपि साधु इति ज्ञायते। तथा च अग्निसोमौ इति असाधु इति तु वक्तुं न शक्यते। परन्तु पूर्वोक्तरीत्या अग्निसोमौ इत्यस्य साधुत्वकथनात् अग्निसोमौ इत्यस्य असाधुत्वं प्राप्नोति इति शंका जायते। अत्र इदं समाधानं। तत्र पूर्वमेव द्वन्द्वसमासात् पराक् अग्निशब्दः गुणसादृश्येन कस्मिंश्चित् माणवके प्रयुक्तः, अथवा कस्यचित् माणवकस्य नाम अग्निः इति। इत्युक्ते अग्निरिति सदृशलाक्षणिको वा अप्रसिद्धसंज्ञा वा, एवं सोमशब्दोऽपि। सोमशब्दो कस्यचित् सोम इति नाम, अथवा सोमसदृशः अयम्। तेन अग्निश्च सोमश्च इति सदृशलाक्षणिकयोः अग्निसोमशब्दयोः, अथवा अप्रसिद्ध व्यक्तिबोधकयोः अप्रसिद्धसंज्ञारूपयोः अग्निसोमशब्दयोर्वा द्वन्द्वे कृते इदानीम् अग्निसोमशब्दः गौणलाक्षणिकः वर्तते, अप्रसिद्धसंज्ञारूपो वा वर्तते इति कृत्वा अत्र ईदग्नेः सोमवर्णयोः इति सूत्रेण ईत्वं वा, अनन्तरम् अग्नेः स्तोमसोमाः इति सूत्रेण षत्वं वा न भवति। यतोहि द्वन्द्वसमासकरणकाले एव अग्निसोमशब्दयोः गौणार्थत्वप्रतीतिः अस्ति इति कृत्वा इदानीं गौणमुख्यपरिभाषा अत्र प्रवर्तते। गौणमुख्यपरिभाषया अत्र ईत्वषत्वयोः वारणं भवति। अतश्च अग्निसोमौ इति रूपं साध्वेव इति एवं समाधानं वक्तुं शक्यते। इदानीं ततश्च अग्निसोमौ इति उभयोः साधुत्वं भवति वा इति चेत् उभयोरपि साधुत्वं स्वीकार्यमेव। उभयविध प्रयोगदर्शनात्, भाष्ये उभयविध प्रयोगदर्शनात् क्वचित् द्वन्द्वसमासकरण अनन्तरं गौणार्थत्वविवक्षा, क्वचित् गौणार्थत्वविवक्षा अनन्तरं द्वन्द्वसमासकरणम् इति
कल्पना स्वीकरणीया यतोहि स्थितस्य गतिश्चिन्तनीया इति खलु न्यायः शास्त्रञ्च शिष्टप्रयुक्तानाम् अन्वाख्यायकमेव न तु नूतनतया किमपि नूतनं शब्दं नैव सम्पादयति अतः एव स्थितस्य गतिश्चिन्तनीया इति न्यायमनुसृत्य उभयविधविवक्षापि अत्र स्वीकार्या तेन उभयोरपि अग्निशोमौ अग्निसोमौ इति उभयोरपि साधुत्वं सिद्ध्यति एवं द्वेधा विवक्षायाम् एतद् भाष्यमेव इत्युक्ते अग्नेस्तुत्स्तोमसोमाः इति सूत्रस्थ भाष्यमेव तत्र प्रमाणम् इति अस्माभिः ज्ञातव्यम्। इतः प्राक् पाठे गौणमुख्यपरिभाषा पदकार्यमात्रे प्रवर्तते न तु प्रातिपदिककार्ये इत्युक्तम्। इदानीं तत्र काचन शङ्का उत्थिता भवति तादृशशङ्का समाधानपूर्वकं परिभाषायाः पदकार्यमात्रविषयत्वं साध्यते अधुना। तत्र शास्त्रे पदसंस्कारपक्षः वाक्यसंस्कारपक्षश्च इति द्वौ पक्षौ स्तः। तत्र पदं संस्कार्यत्वेन स्वीकृत्य यदि व्याकरणशास्त्रीयकार्याणि प्रवर्तयामः तदा सः पदसंस्कारपक्षः इत्युच्यते। यदि वाक्यं संस्कार्यत्वेन स्वीकृत्य तत्र च पदानां संस्कारं यदि साधयामः तदा वाक्यसंस्कारपक्षः इत्युच्यते। यथा रामः इति पदं साधनीयम् इति कृत्वा तत्र रामासु इति निष्पाद्य तत्र ऋत्वविसर्गादिकं कृत्वा रामः इति पदं सम्पाद्यते। अनन्तरं आगच्छति इति पदं च पृथक् संस्क्रियते। तयोः अभिसम्बन्धे रामो गच्छति इत्यादि भवति। अयं पदसंस्कारपक्षः इत्युच्यते। वृद्धिरादैचित् सूत्रभाष्ये अयं पक्षः सूचितः। संस्कृत्य पदान्युत्सृज्यन्ते तेषां यथेष्टमभिसम्बन्धो भवति आहरपात्रं पात्रमाहर इति। एतद्रीत्याश्रयणे सः पदसंस्कारपक्षः इत्युच्यते। इदानीं वाक्यम् एकं संस्कार्यत्वेन स्वीकृत्य यदि व्याकरणसूत्राणि प्रवर्त्यन्ते तदा वाक्यसंस्कारपक्षः। इदानीं शिवो वन्द्यः इदानीं स्वादिसन्धिप्रकरणं सर्वमपि प्रायशः तादृशमेव भवति। शिवो वन्द्यः इति वाक्यं संस्कार्यत्वेन स्वीकृत्य तत्र शिवस् वन्द्यास् इति विभागं कृत्वा तत्र ऋत्वं कृत्वा शिवर्वन्द्यः इति सम्पाद्य अनन्तरं हसिचा इति सूत्रेण उत्वं क्रियते। शिवो वन्द्यः इति रूपं सम्पाद्यते। रूपं नाम वाक्यात्मकं रूपं। यदि केवलं पदसंस्कारपक्षः स्यात् पूर्वं शिवः इति पदं निष्पन्नं वन्द्यः इति पदं च पृथक् पृथक् निष्पन्नं तत्र शिवः वन्द्यः इत्येव भवति। शिवो वन्द्यः इति साधयितुमेव न शक्यते। तत्र हसिपरे पूर्वं रोः अभावात्। अतः एतादृश प्रमाणानि दृष्ट्वा अस्माभिः वाक्यसंस्कारपक्षः अपि अत्र अस्ति इति अङ्गीक्रियते। परन्तु उभयोः पक्षयोः वाक्यसंस्कारपक्ष एव मुख्यः पक्षः। यतोहि वाक्यस्यैव लोके अर्थबोधनाय प्रयुज्यमानत्वात्। तस्मिन् पक्षे गौर्वाहीकः पठति गां वाहीकं पाठय इति वाक्यं यदा संस्क्रियते तदा गोः पठनकर्तृत्वम् अथवा पाठनकर्मत्वं वा पूर्वं निर्धार्यम्। तदा एव कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिः अनन्तरं कार्याणि च भवन्ति। इदानीं द्वितीया विभक्तिकरणात् प्रागेव कर्मत्व कर्तृत्व निर्धारणाय गो
प्रातिपदिकार्थस्य पठन कर्तृत्वं पाठन कर्मत्वं च यदा अस्माभिः स्वीक्रियते तदा तत्र अन्वय योग्यता नास्ति। मुख्य गौः पठनकर्ता भवितुं नार्हति, मुख्य गौः पाठन कर्मापि भवितुं नार्हति। अतः लक्षणया गोशब्दः गोसदृश वाहिकं बोधयति, गोशब्दः गां वाहिकं पाठय इत्यत्र गोशब्दः गोसदृश वाहिकं बोधयति इति पूर्वमेव निर्धार्य अनन्तरं गोसदृश माणवकस्य अथवा गोसदृश वाहिकस्य पठनकर्तृत्वं गोसदृश वाहिकस्य पाठनकर्मत्वं च निर्धार्य प्रथमा विभक्तिः द्वितीया विभक्तिः तत्र योजनीया। तथा च गौर्वाहिकः पठति गां वाहिकं पाठय इत्यादिषु प्रातिपदिक संस्कार वेलायाम् इत्युक्ते प्रथमा विभक्ति द्वितीया विभक्ति योजन वेलायामेव गौणार्थत्व प्रतीतिः अस्ति इति कृत्वा पूर्वं यदुक्तम् अस्माभिः परिनिष्ठितस्य पदान्तरयोगे गौणार्थत्व प्रतीतिः इति गौणमुख्य परिभाषा पदकार्ये एव प्रवर्तते इत्यत्र बीजम् इत्यादि कथनम् असङ्गतम्। प्रातिपदिक संस्कार वेलायामपि गौणार्थत्व प्रतीते सत्वात् गौणमुख्य परिभाषा पदकार्ये एव प्रवर्तते, प्रातिपदिक कार्ये न प्रवर्तते। तत्काले गौणार्थस्य प्रतीतेरभावादित्यादि कथनं च अयुक्तम् इति वाक्य संस्कार पक्षमाश्रित्य अत्र शंका वर्तते। तत्र इदं समाधानं प्रयोक्ता वाक्य प्रयोक्ता श्रोतुः अर्थबोधार्थं वाक्यं प्रयुङ्क्ते। तत्र प्रयोक्ता पूर्वं जानाति चेदपि गौः गाम् इत्यादि पदानि गौणार्थे मया प्रयुज्यन्ते इति पूर्वं जानाति चेदपि श्रोता ज्ञातुं न प्रभवति। यतोहि श्रोता शब्दप्रयोगानन्तरमेव ज्ञातुं प्रभवति। अयं वक्ता च प्रातिपदिकं प्रयोक्तुं न प्रभवति, अपदं न प्रयुञ्जीत इति निषेधात्। अतश्च पूर्वं पदानि संस्कृत्य पदान्तरेण संयोज्य यदा प्रयुङ्क्ते तदैव श्रोता ज्ञातुं प्रभवति अयं शब्दः गौणार्थकः इति। अतः गौणार्थ प्रतीतेः प्रागेव कार्याणि प्रवृत्तानि इति कृत्वा अनन्तरं प्रतीता जाता गौणार्थ प्रतीतिः पूर्वकाल प्रवृत्त कार्याणि निवारयितुं न प्रभवति। तत्र अर्थात् एतादृशस्थले पदसंस्कारपक्ष एव आश्रयणीयः न तु वाक्यसंस्कारपक्षः इति एकः गूढाशयः। अपि च श्रोतुः गौणार्थप्रतीतिरेव गौणमुख्यपरिभाषा प्रयोजिका न वक्तुः गौणार्थप्रतीतिः इति च अत्र गूढतया वर्तते इति अस्माभिर्ज्ञातव्यम्। अत एव भाष्यकारेणापि तत्र तत्र अत्वं त्वं संपद्यते त्वद्भवति अमहान् महान् भूतः महद्भूतः इत्येवं प्रयोगः कृतः। तत्र अत्वम् इत्यत्र नैसमभिव्याहारे युष्मच्छब्दः आरोपितं स्वार्थं बोधयति, आरोपितमर्थं बोधयति, न तु मुख्यमर्थम्। एवं अमहान् इत्यत्र महच्छब्दोऽपि आरोपितमहत्वार्थक एव। अतश्च गौणार्थकत्वात् अत्र अत्वम् इत्यत्र त्वाहौसौ इति सूत्रेण युष्मच्छब्दे मपर्यन्तस्य त्वादेशकरणम्, अमहान् इत्यत्र शान्तमहतः संयोगस्य इति सूत्रेण उपधा दीर्घकरणञ्च असङ्गतं स्यात्। यतोहि भाष्यकारः प्रयोक्ता जानात्येव मया युष्मच्छब्दः गौणार्थे प्रयुज्यते,
महच्छब्दः गौणार्थे प्रयुज्यते इति भाष्यकारः जानात्येव, तथापि गौणार्थत्वं जानन्नपि सः त्वादेश दीर्घाद्रूप कार्यं कृतवान्। एतत् कारणं ज्ञापयति श्रोतुः गौणार्थ प्रतीतिरेव गौणमुख्य परिभाषा प्रवृत्तौ प्रयोजिका न तु प्रयोक्तुः गौणार्थ प्रतीतिः इति। अपि च प्रयोक्तुरपि गौणार्थत्व प्रतीतिः पदांतर समभिव्याहार अनंतरमेव न तु ततः पराक् इति अर्थवत् सूत्र भाष्यादपि ज्ञायते। पूर्वं प्रयोक्तुः गौणार्थ प्रतीतिः भवतीत्यंगीकृत्य समाधानमुक्तम्। इदानीम् उच्यते प्रयोक्तुरपि गौणार्थत्व प्रतीतिः पदांतर समभिव्याहार काले एव न तु ततः पराक् इति अर्थवत् सूत्र भाष्य द्वारा निरूपयति। तत्र अर्थवत् सूत्र भाष्ये वार्तिककारेण एवम् उक्तम्, अत्र वाक्यस्य प्रातिपदिक संज्ञा प्राप्नोति तदर्थं प्रतिषेधो वक्तव्यः। यतोहि वाक्यस्यापि अर्थः अस्ति, अर्थवत्वात् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा प्राप्नोति तदर्थं प्रतिषेधः वक्तव्यः इति। कुत्र इत्युक्ते देवदत्त गाम अभ्याज शुक्लां, देवदत्त गाम अभ्याज कृष्णाम् इत्यादि वाक्येषु प्रातिपदिक संज्ञा प्राप्नोति तदर्थं प्रतिषेधो वक्तव्यः इत्युक्तम्। अनन्तरं वाक्ये पदार्था एव पदान्येव सन्ति, वाक्यार्थे पदार्था एव सन्ति, तदतिरिक्ततया कः अस्ति इति आशंक्य पदार्थाभिसंबन्धः वाक्यात् प्रतीयते। अतः तत्र पदार्थ संसर्गरूपार्थबोधकत्वात् वाक्यस्य प्रातिपदिक संज्ञा प्राप्नोति इति तदर्थं प्रतिषेधो वक्तव्यः इति निरूपणं कृतं। तत्र देवदत्त गामभ्याज शुक्लाम् इति सर्वस्मिन् वाक्ये उच्चरिते कश्चन अर्थः प्रतीयते, परन्तु देवदत्त इत्युक्ते कर्ता निर्दिष्टः, कर्म क्रियागुणौ च अनिर्दिष्टौ, गामित्युक्ते कर्म निर्दिष्टं, कर्ता क्रियागुणौ च अनिर्दिष्टौ, अभ्याज इत्युक्ते क्रिया निर्दिष्ट कर्तृकर्मणि गुणश्च अनिर्दिष्टः, शुक्लाम् इत्युक्ते गुणो निर्दिष्टः कर्तृकर्मणि क्रिया च अनिर्दिष्टा। इहेदानीं देवदत्त गामभ्याज शुक्लाम् इत्युक्ते सर्वं निर्दिष्टं, देवदत्त एव कर्ता नान्यः, गौरेव कर्म नान्यत्, अभ्याजैव क्रिया नान्या, शुक्लामेव न कृष्णाम् इति। एतेषां पदानां सामान्ये वर्तमानानां यद्विशेषे अवस्थानं स वाक्यार्थः। तस्मात् वाक्यस्य अर्थवत्वात् प्रतिषेधः प्रातिपदिक संज्ञा प्रतिषेधः कार्यः इति तत्र भाष्ये उक्तम्। एतेन किं ज्ञायते, तत्र गाम् इत्युक्ते कर्म निर्दिष्टम् इति भाष्ये उक्तम्। केवलं गाम् इत्युक्ते कथं कर्म निर्दिष्टं भवति, तत्र कर्मत्वं क्रियानुरूपितं खलु, क्रियासम्बन्धं विना कर्मत्वं न प्रतीयते, कर्मत्वं विना द्वितीया विभक्तिः न भवति, कथम् एवम् उक्तम् इत्युक्ते तत्र प्रयोक्ता अपि पूर्वं गाम् इति पदसंस्कारपक्षमाश्रित्य संस्करोति, प्रयुङ्क्ते, अनन्तरं वाहीकं पाठय इत्यादि पद संबद्धं कृत्वा वाक्यं प्रयुङ्क्ते इत्युक्ते अन्वययोग्य यत्किञ्चित् क्रियां मनसि कृत्वा गाम् इत्यस्य संस्कारः कर्तव्यः प्रयोक्तरापि। एवं
देवदत्ता गाम अभ्याज वाहीकः गौः वाहीकः आगच्छति इत्यादि पदे वाक्येषु एकैकस्यापि पदस्य तत्तदन्वय योग्य क्रियां मनसि बुद्ध्वा प्रथमतः पदस्यैव संस्कारः कर्तव्यः अनन्तरं पदान्तर संसर्गं संसाध्य यदा पश्यति तदा तस्य गौणार्थत्व प्रतीतिः भवति। प्रथमत एव गौणार्थं मनसि निधाय संस्कारं करोतीति न, पूर्वं कारकमात्र प्रयोगे यत्किंचित् क्रियां मनसि निधाय अन्वययोग्य क्रियां स्वीकृत्य कर्मत्वं विभक्तिं च साधयति एवं क्रियामात्र प्रयोगे यत्किंचित् कर्तृकर्मादिकं मनसि कृत्वा क्रियापदं च सम्पादयति अनन्तरं तेषां सम्बन्धो भवति। अतश्च गाम् इत्युक्ते कर्मनिर्दिष्टम् अनन्तरं देवदत्तगामभ्याज इत्युक्ते गामेव कर्म नान्यः इत्यादि नियमः प्रतीयते इत्यादिकं सर्वं तदा उपपादयितुं शक्यते यदा प्रयोक्तापि पदसंस्कारपक्षमाश्रित्य पदं संस्करोति अनन्तरमेव पदान्तरसम्बन्धे सति गौणार्थत्वं प्रतिपद्यते इति अंगीक्रियते तदा एव सर्वं व्याख्यातुं शक्यते। अर्थात् कः अभिप्रायः इत्युक्ते पदसंस्कारपक्षमाश्रित्य एतादृशानि कार्याणि सम्पादनीयानि। अत्र वाक्य संस्कारपक्षमाश्रित्य दोषस्तु नापादनीयः। व्यवस्थितयोः द्वयोः पक्षयोः अन्यतरपक्षेण लक्ष्यनिर्वाहे पक्षान्तरेण दोषदानम् अनुचितम् इति हि न्यायः इति हि सिद्धान्तः। अतश्च प्रयोगाः एवं सन्ति, प्रयोगानुसारेण व्यवस्था अस्माभिः एवं अथवा शास्त्रेण वा कल्पनीया भवति। अतः प्रयोक्तुरपि न केवलं श्रोतुः, प्रयोक्तुरपि वाक्यस्थ पदानां संस्कारः पृथगेव पदान्तर संबंधं विना एव संस्कारः प्रवर्तते। अनन्तरमेव पदान्तर संबंधः अनन्तरं गौणार्थत्व प्रतीतिः इत्यादिकं भवति। तथा सति किं भवति इत्युक्ते अनन्तरं प्रवृत्ता गौणार्थत्व प्रतीतिः श्रोतुर्वा भवतु प्रयोक्तुर्वा भवतु अनन्तरं जायमाना गौणार्थ प्रतीतिः पूर्वं प्रवृत्त कार्यं अंतरंगत्वात् पूर्वं प्रवृत्त कार्यं निवर्तयितुं न प्रभवति इति सिद्ध्यति। तथा च अर्थवत् सूत्र भाष्यानुसारेण प्रयोक्तुरपि पूर्वं गौणार्थ प्रतीतिः न भवति अनन्तरमेव इति। अर्थात् एतादृशस्थले पदसंस्कारपक्ष एव आश्रयणीयः न वाक्यसंस्कारपक्षः इति च गूढाशयः इति अस्माभिः अत्र ज्ञातव्यः। अत्र अन्या काचित् शङ्का जायते। गौर्वाहीकः आगच्छति गां वाहीकं पाठय इत्यादिषु गौणार्थबोधकेषु गौणमुख्यपरिभाषा द्वारा शास्त्रीय कार्यं न प्रवर्तते इति। तत्र किमपि कार्यसाधनाय श्रोतुः गौणार्थ प्रतीतिरेव गौणमुख्य परिभाषा प्रयोजिका न प्रयोक्तुः गौणार्थ प्रतीतिः इति। प्रयोक्तुरपि गौणार्थ प्रतीतिः अनन्तरमेव भवति इत्यादि किमपि कल्पितं पूर्वं। तादृशं किमर्थम्? अन्यः कश्चन प्रसिद्धः श्लोकः वैयाकरणलोके प्रसिद्धः श्लोकः दृश्यते। अभिव्यक्त पदार्था ये स्वतंत्रा लोकविश्रुताः शास्त्रार्थस्तेषु कर्तव्यः शब्देषु न तदुक्तिषु इति। एतदनुसारेण गौणार्थकेष्वपि शब्देषु
शास्त्रविहितं कार्यं प्रवर्तते। अतः मुख्यार्थेषु गौणमुख्यपरिभाषा प्रवर्तते, गौणार्थस्थले तु अनेन श्लोकेन श्लोकरूपपरिभाषया गौणार्थेष्वपि कार्यं भवति खलु इति। परन्तु अत्र समाधानम् एवम् उच्यते, अभिव्यक्तपदार्थाये स्वतन्त्रालोकविश्रुताः इति श्लोकः न अपूर्वः गौणमुख्यपरिभाषातः भिन्नः अपूर्वपरिभाषात्मको न, किन्तु गौणमुख्यन्यायसिद्धार्थ अनुवादक एव। अतः यथा गौणमुख्यन्यायः पदकार्यविषये एव प्रवर्तते न प्रातिपदिककार्ये, तथा अयं श्लोकोऽपि। अतः अभिव्यक्तपदार्थाय इति श्लोकः प्रातिपदिककार्येऽपि प्रवर्तते इत्यादिकं न चिन्तनीयम्। अस्य श्लोकस्य अर्थः कः इति किञ्चित् चिन्तयामः। तत्र स्वतन्त्राः इत्युक्ते गुणयोगादिनिमित्तक लक्षणाव्यापारं विना प्रयुज्यमानाः लोकविश्रुताः, लोके प्रयोगद्वारा प्रसिद्धिं प्राप्ताः, अतएव अभिव्यक्तपदार्थाः मुख्यार्थबोधकाः ये शब्दाः तेषु शास्त्रार्थः कर्तव्यः। शास्त्रस्य अर्थः नाम प्रवृत्तिरूपः अर्थः कर्तव्यः। इत्युक्ते गौणलाक्षणिकानि परित्यज्य अप्रसिद्धसंज्ञादिकञ्च परित्यज्य ये मुख्यार्थबोधकाः शब्दाः सन्ति तेष्वेव शास्त्रबोधितकार्यम् आन्महतसमानाधिकरणजातीययोः राजश्वेश्वराद्यतु अग्नेस्तुत् स्तोमसोमः इत्यादि शास्त्रविहितकार्याणि तेष्वेव प्रवर्तन्ते, शब्देषु न तदुक्तिषु। मुख्यार्थात् भिन्न अर्थबोधकेषु इत्युक्ते गौणलाक्षणिकेषु वा प्रसिद्धसंज्ञा बोधकेषु वा शब्देषु शास्त्रार्थः न कर्तव्यः इति तस्य अर्थः। अत्र केचन तदुक्तिषु इत्यस्य अर्थम् एवमपि वर्णयन्ति, तेष्विव उक्तिः तदुक्तिः। అంటే प्रसिद्धार्थेषु यादृश शब्दः अस्ति तादृश एव शब्दः अप्रसिद्धार्थेपि वर्तते। इत्युक्ते प्रसिद्धार्थे मृगविशेषे यादृशः सिंहशब्दः अस्ति स एव सिंहशब्दः सिंहसदृशमाणवकरूपार्थेपि अस्ति। इदानीं तदुक्तिः तेष्विव मुख्यार्थेष्विव विद्यमाना उक्तिः नाम गौणार्थबोधिका। इदानीं गौणार्थबोधिका शब्दव्यक्तिः तेषु शास्त्रार्थः न कर्तव्यः इति अन्ततो गत्वा अयमेव अर्थः गौणमुख्यपरिभाषया यः अर्थः बोधितः स एव अर्थः अनेन श्लोकेनापि बोधितः इति ज्ञातव्यम्। अतः अयं श्लोकरूपः अपूर्वमर्थं बोधयति इति नैव मन्तव्यम्। गौणमुख्यन्यायस्य प्रातिपदिककार्य अविषयत्वं मुनित्रयसम्मतम्। अर्थात् गौणमुख्यन्यायः पदकार्यमात्रविषयकः न तु प्रातिपदिककार्यविषयकः इत्यत्र मुनित्रयसम्मतिरस्ति। कथम् इति चिन्तयामः। इदानीं पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति एकं सूत्रमस्ति। तत्र पूर्वपरादिशब्दानां सर्वनामसंज्ञा भवति असंज्ञायां, संज्ञायां तु सर्वनामसंज्ञा न भवति इत्यर्थः। तत्र यदि पूर्वशब्दः कस्मिंश्चित् व्यक्तिविशेषे संज्ञारूपतया प्रयुक्तः तदा पूर्वशब्दः
व्यक्ति विशेष मात्र बोधको भवति तदा सर्वनाम संज्ञा प्रयुक्त कार्य सर्वनाम संज्ञा वारणार्थं तत्प्रयुक्त कार्यवारणार्थं च पाणिनिना असंज्ञायाम् इति सूत्रे निविष्टम्। एवं सर्वादीनि सर्वनामानि इति सूत्रे भगवता कात्यायनेनापि संज्ञोपसर्जन प्रतिषेधः इति वार्तिकं कृतम्। यदा सर्वादिशब्दाः संज्ञाभूताः व्यक्तिविशेष संज्ञाभूताः तदा सर्वनाम संज्ञा न भवति इति प्रतिषेधो वक्तव्यः इति वार्तिकम् आरब्धम्। इदानीं सर्वशब्दः यदा अथवा न केवलं सर्वशब्दः सर्वादिगणे पठिताः सर्वेपि यदा व्यक्तिविशेषे संज्ञारूपेण निवेश्यन्ते तदा व्यक्तिविशेषमात्रबोधकाः भवन्ति। यदा तदा अप्रसिद्धसंज्ञासदृशो भवति। यदा दशरथेन कृता रामसंज्ञा स्वपुत्रस्य राम इति संज्ञा कृता सैव संज्ञा आधुनिके पुरुषविशेषे संज्ञात्वेन यदा विनियुज्यते तदा अप्रसिद्धसंज्ञा भवति। तद्वत् सर्वादिसंज्ञाः अपि व्यक्तिविशेषे प्रयुक्ताश्चेत् अप्रसिद्धसंज्ञाः भवन्ति, व्यक्तिविशेषमात्रबोधकाः भवन्ति। तत्र सर्वनामसंज्ञा वारणार्थं कात्यायनेन संज्ञोपसर्जन प्रतिषेधः इति वार्तिकम् आरब्धम्। अत एव सर्वो नाम कश्चित् तस्मै सर्वाय देहि इत्येव न तु सर्वस्मै देहि इति। इदं सर्वमपि भगवता पतञ्जलिना निराकृतं सर्वनामानि इति महासंज्ञाकरण सामर्थ्यात् अयम् अर्थः लभ्यते। तदर्थम् एतादृश प्रयत्न वार्तिककरण रूपम् असंज्ञायाम् इति पद निवेशन रूपं पदनिवेशन रूपः प्रयत्नः न कार्यः इति तेषाम् अभिप्रायः। इत्युक्ते सर्वादीनि सर्वनामानि इत्युक्ते सर्वनामा इति महती संज्ञा कृता, महत्याः संज्ञायाः करणे प्रयोजनम् अन्वर्थसंज्ञा आश्रयणं सर्वेषां नामानि सर्वनामानि स्वीय सर्वार्थबोधकानामेव सर्वनामसंज्ञा भवति। यदा व्यक्तिविशेषे संज्ञात्वेन नियुज्यन्ते विनिवेश्यन्ते तदा केवलं व्यक्तिविशेषमात्रबोधकत्वात् स्वीय सर्वार्थबोधकत्व अभावात् सर्वनामसंज्ञा न भवति इति कृत्वा अत्र दोषो न भवति इति भाष्यकारस्य पतञ्जलेः आशयः। इदानीं सर्वनामसंज्ञा प्रातिपदिककार्यम्। सर्वनामसंज्ञा प्रयुक्तस्मै प्रभृतिकार्याण्यपि प्रातिपदिककार्याण्येव प्रातिपदिकप्रकृतिकप्रत्ययनिमित्तकत्वात्। ततश्च अत्र प्रातिपदिककार्ये अपि यदि गौणमुख्यपरिभाषा प्रवर्तेत तदा पूर्वोक्तस्थलेषु गौणमुख्यपरिभाषया एव सर्वनामसंज्ञा वारणं भवति इति कृत्वा तत्र पाणिनिना असंज्ञायाम् इति करणं, वार्तिककारेण संज्ञोपसर्जन प्रतिषेधः इति निषेधकरणं, पतञ्जलिना सर्वनामेति महासंज्ञाकरण सामर्थ्यात् अन्वर्थतामाश्रित्य दोषवारणम्, एतादृश प्रयासः सर्वोपि विफलः स्यात्। अयं प्रयासः किं बोधयति इत्युक्ते प्रातिपदिककार्ये गौणमुख्यपरिभाषा न प्रवर्तते। अतः ये पूर्वोक्तस्थलेषु गौणमुख्यपरिभाषायाः अप्रवर्तनात् तत्र सर्वनामसंज्ञा वारणाय पाणिनिना कात्यायनेन पतञ्जलिना च कृतः प्रयासः सफलो भवति इति सिद्ध्यति। अतश्च एतत् अनुसारेणापि ज्ञायते गौणमुख्यपरिभाषा पदकार्ये एव प्रवर्तते न तु प्रातिपदिककार्ये इति। एतावत्पर्यन्तं गौणमुख्यपरिभाषा पदकार्ये प्रवर्तते,
न प्रातिपदिककार्ये इत्यादिकं बहुधा स्थापितं, परन्तु एवं कथने ओत्सूत्र भाष्येण सह विरोध इव भाति। कथमिति चेत् तत्र गौर्वाहीकः गां पाठय इत्यादौ गौणार्थ प्रतीतिरस्तीति कृत्वा गौणमुख्यन्याय प्रवृत्त्या गोतोणित् इति नित्वप्रयुक्त वृद्धेः ओत औतोंशसोः इति सूत्रेण आत्वस्य च अप्रवृत्तिः प्रवृत्तिः न भवति इत्याशङ्क्य तत्र समाधानम् एवमुक्तम् अर्थाश्रये एतदेवं भवति शब्दाश्रये च वृद्ध्यात्वे इति समाधानं कृतं। तत्र अर्थाश्रये कार्ये गौणमुख्यपरिभाषा प्रवर्तते, परन्तु वृद्ध्यात्वे तु शब्दाश्रये, अतः अत्र गौणमुख्यपरिभाषा न प्रवर्तते इति अर्थः प्रतीयते। इदानीं भवद्भिः पदकार्ये प्रवर्तते प्रातिपदिककार्ये न प्रवर्तते इति यदुक्तं तत् अस्मात् न प्रतीयते, अनेन सह विरुद्धमिव प्रतीयते इति शंका। तत्र समाधानम् एवम् अर्थाश्रये एतदेवं भवति शब्दाश्रये च वृद्ध्यात्वे इत्यस्य अर्थः एवम् अस्माभिः वर्णनीयः, व्याख्यातृभिः वर्णितश्च। अर्थाश्रये इत्युक्ते लौकिक अर्थवत्वयोग्य पदाश्रये एष न्यायः। लौकिकार्थवत्वयोग्यं पदमेव भवति, तादृश पदाश्रय कार्ये गौणमुख्यन्यायः प्रवर्तते। शब्दाश्रये च वृद्ध्यात्वे इत्यस्य लौकिकार्थवत्व रहित शब्दाश्रये इत्युक्ते प्रातिपदिकाश्रये, प्रातिपदिकस्य लोके प्रयोगः नास्ति इति कृत्वा लौकिकार्थवत्वयोग्यता नास्ति, लौकिकार्थवत्वयोग्यता रहित प्रातिपदिकरूप शब्दाश्रये एते वृद्ध्यात्वे इत्युक्ते प्रातिपदिकाश्रये इत्येव अर्थः। अतः पूर्वोक्त सिद्धान्तेन साकं ओत्सूत्र पूर्वोक्त सिद्धान्तस्य ओत्सूत्र भाष्येण साकं विरोधः कोऽपि नास्ति। परन्तु अत्र काचन शंका भवेत्, यत्र अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा प्रवर्तते तत्रैव गौणमुख्यपरिभाषा प्रवर्तते। अर्थवत्परिभाषा अर्थवत्येव शास्त्रीयकार्यं भवति इति बोधयति, इयं परिभाषा च मुख्यार्थक शब्दे एव कार्यं भवति इति बोधयति। अतः उभयोः समानविषयत्वम् अस्ति। परन्तु अर्थवत् परिभाषा विशिष्टरूपोपादाने एव प्रवर्तते इति च तत्र निरूपितमस्ति। परन्तु औतोंशसोः इति सूत्रे ओतः इति तत्र ओतः इत्येव वर्तते, तत्र विशिष्टरूपोपादानं नास्ति। अतः तत्र औतोंशसोः इति सूत्रोदाहरणे विषये गां पाठय इत्यादौ गौणमुख्यपरिभाषायाः प्रवृत्ति कथनं कथं संगच्छते इति शंका वर्तते। परन्तु अत्र औतोंशसोः इति सूत्रे वार्तिककारेण न्यासान्तरं प्रदर्शितम् गोतः अंशसोः इति। तत्र गोतः गोशब्दस्य गोशब्दात् अंशसोः परयोः पूर्वप्रयोः स्थाने आकारादेशो भवति इति तस्य अर्थः। एवं गोतः इति करणात् गोशब्दस्थले एव इदं सूत्रं प्रवर्तते। अचिनवम् इत्यादि तिङन्तस्थले अचिनो अम् इत्यत्र इदं सूत्रं न प्रवर्तते। अन्यथा तु अचिनो अम् इत्यत्रापि ओकारस्य अंपरत्वात् औतोंशसोः इति सूत्रं प्रवर्तेत इति शंका वर्तते। तत् शंका वारणाय वार्तिककृता गोतः अंशसोः इति न्यासान्तरं कृतम्। इदानीं तत् न्यासरीत्या गोतः इति विशिष्ट रूपोपादानम् अस्ति इति
तत्र अर्थवद्ग्रहणपरिभाषा प्रवर्तते। तत् तत् सम्बन्धात् एतादृश औतोंशसोः इति न्यासेपि अर्थवद्ग्रहणपरिभाषा गौणमुख्यपरिभाषा च प्रवर्तते इति स्वीकार्यम्। अन्यथा तु फलभेदः स्यात् इत्यभिप्रायेण। अतः गां पाठय इत्यादौ औतोंशसोः इत्यत्रापि गौणमुख्यपरिभाषा प्रवर्तनं सञ्चारणं न दोषाय भवति, युक्तमेव इति एतद्ग्रन्थस्य सारांशः। एतावत्पर्यन्तं गौणमुख्यपरिभाषायाः द्वितीयपाठे अन्ये केचन अंशाः पूर्वपाठसम्बद्धाः, पूर्वपाठे कथञ्चित् प्रतिपादिता अपि पुनः विस्तरेण अत्रापि विशिष्य पाठिताः इति कृत्वा अयं पाठः पूर्वपाठश्च उभौ मिलित्वा गौणमुख्यपरिभाषायाः विषयं सम्यक् बोधयतः इति भावयामि। शम्।